विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। प्रेम से बोले विष्णु भगवान की जय। श्री सत्यनारायण भगवान की जय। श्री सत्यनारायण व्रत कथा दूसरा अध्याय। निर्धन ब्राह्मण तथा काष्ठ क्रेता की कथा। श्रुत उवाच अथान्यत् संप्रवक्ष्यामि कृतंगेन पुराद्विजा कश्चित् काशीपुरे रम्ये यासीत् विप्रोति निर्धनः चतुर्भ्यां व्याकुलो भूत्वा बभ्राम नित्यं बभ्राम भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपस्थं पप्रक्ष द्विजमादरात् किमर्थं भ्रमसे विप्र मही नित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां द्विसत्तम। ब्राह्मण उवाच ब्राह्मणोऽतिदरिद्रोऽहं भिक्षार्थं वै भ्रमे महीम् उपायं यदि जानासि कृपया कथय प्रभो। वृद्ध ब्राह्मण उवाच सत्यनारायणो विष्णुर्वाञ्छितार्थः फलप्रदः तस्य तं पूजनं विप्र कुरुष्व व्रतमुत्तमं यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च वृद्धस्यापि विप्राया भाष्य यत्नतः सत्यनारायणो वृद्धस्तत्रैवान्तर्धीयत तद्व्रतं संकरिष्यामि यदुक्तं ब्राह्मणेन वै इति संचित्य विप्रोषौ रात्रौ निद्रां न लब्धवान्। ततः प्रातः समुत्थाय सत्यनारायणव्रतं करिष्य इति संकल्प्य भिक्षार्थमगमद्विजः। तस्मिन्नेव दिने विप्रः प्रचुरं द्रव्यमाप्तवान् तेनैव बन्धुभिः सार्धं सत्यस्य व्रतमाचरत्। सर्वदुःखविनिर्मुक्तः सर्वसम्पत्समन्वितः बभूव स द्विजश्रेष्ठो व्रतस्यास्य प्रभावतः। ततः प्रभृतिकालं च मासि मासे व्रतं कृतम्। एवं नारायणस्येदं व्रतं कृत्वा द्विजोत्तमः सर्वपापविनिर्मुक्तो दुर्लभं मोक्षमाप्तवान्। व्रतमस्य यदा विप्र पृथिव्यां संकरिष्यति तदैव सर्वदुःखं तु मनुजस्य विनश्यति। एवं नारायणेनोक्तं नारदाय महात्मने मया तत्कथितं विप्रा किमन्यत् कथयामि वः। ऋषय ऊचुः तस्माद् विप्रासुटङ्केन पृथिव्यां चरितं मुने तत्सर्वं श्रोतुमिच्छामः श्रद्धास्माकं प्रजायते। श्रुत उवाच शृणुध्वं मुनयः सर्वे व्रतङ्गेन कृतं भुवि। एकदा स द्विजवरो यथा विभो विस्तरै बन्धुभिः स्वजनैः सार्धं व्रतं कर्तुं समुद्यतः। एतस्मिन्तरे काले काष्ठक्रेता समागमत् वहि काष्ठं च संस्थाप्य विप्रस्य गृहमाययौ। तृष्णया पीडितात्मा च दृष्ट्वा विप्रं कृतं व्रतं प्रणपत्य द्विजं प्राह किमिदं क्रियते त्वया कृते किं फलमाप्नोति विस्तराद् वद मे प्रभो। विप्र उवाच सत्यनारायणस्येदं व्रतं सर्वेप्सितप्रदं तस्य प्रसादाद् सर्वं धनधान्यादिकं वहत्। तस्मादेतद्व्रतं ज्ञात्वा काष्ठक्रेतातिहर्षितः पपौ प्रसादं जलं च भुक्त्वा स नगरं ययौ। सत्यनारायणं देवं मनसा इत्यचिन्तयत काष्ठं विक्रेतु ग्रामे प्राप्यते चाद्यद्धनं तेनैव सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति संचित्य मनसा काष्ठं धृत्वा तु मस्तके जगाम नगरे रम्ये धनिनां यत्र संस्थिते। तद्दिने काष्ठमूलं च द्विगुणं प्राप्तवानसौ। ततः प्रसन्नहृदयः सुपक्वं कदलीफलं शर्कराघृतदुग्धं च गोधूमस्य च चूर्णकं कृत्वैकत्रशपादं च गृहीत्वा स्वगृहं ययौ। ततो बन्धून् समाहूय चकार विधिना व्रतं तद्व्रतस्य प्रभावेण धनपुत्रान्वितो भुवत। इह लोके सुखं भूत्वा चान्ते सत्यपुरं यौ। यौ श्रीस्कन्दपुराणे अन्ये देवरेवाखण्डे श्रीसत्यनारायणव्रतकथायां द्वितीयोऽध्यायः। प्रेम से बोले वृंदावन बिहारी लाल की जय, श्री सत्यनारायण भगवान की जय। ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः। श्री राधा श्री राधा श्री राधा।